संस्कृतनामानि कवि मति वारी नदी इकारान्तं पुल्लिङ्गं नाम कवि कविः कवी कवयः प्रथमा कविं कवी कवीन् द्वितीया कविना कविभ्यां कविभिः तृतीया कवये कविभ्यां कविभ्यः चतुर्थी कवेः कविभ्यां कविभ्यः पञ्चमी कवेः कव्योः कवीनां षष्ठी कवौ कव्योः कविषु सप्तमी हे कवे हे कवि हे कवयः संबोधन इकारान्तं स्त्रीलिङ्गं नाम मति मतिः मती मतयः प्रथमा मतिं मती मतिः द्वितीया मत्या मतिभ्यां मतिभिः तृतीया मतये मत्यै मतिभ्यां मतिभ्यः चतुर्थी मतेः मत्याः मतिभ्यां मतिभ्यः पञ्चमी मतेः मत्याः मत्योः मतीनां षष्ठी मतौ मत्यां मत्योः मतिषु सप्तमी हे मते हे मती हे मतयः संबोध इकारान्तं नपुसकलिङ्गं नाम वारी वारी वारिणी वारिणी प्रथमा वारी वारिणी वारिणी द्वितीया वारिणा वारिभ्यां वारिभिः तृतीया वारिणे वारिभ्यां वारिभ्यः चतुर्थी वारिणः वारिभ्यां वारिभ्यः पञ्चमी वारिणः वारिणोः वारिणां षष्ठी वारिणी वारिणोः वारिषु सप्तमी हे वारे हे वारी हे वारिणी संबोधन इकारान्तं स्त्रीलिङ्गं नाम नदी नदी नद्यौ नद्यः प्रथमा नदीं नद्यौ नदीः द्वितीया नद्या नदीभ्यां नदीभिः तृतीया नद्यै नदीभ्यां नदीभ्यः चतुर्थी नद्याः नदीभ्यां नदीभ्यः पञ्चमी नद्याः नद्योः नदीनां षष्ठी नद्यां नद्योः नदीषु सप्तमी हे नदी हे नद्यौ हे नद्यः संबोधन Thanks for watching. Please like, share, comment and subscribe the channel.